सौभाग्याय चिकितोऽयं महामायी महोत्कटः तारकारी सुरत्राता मारीचक्षोभकारकः विश्वामित्र प्रियो दातो रामो राजीवलोचनः लंकाधिपकुलध्वंसी विभीषणं वरप्रदः विश्वामित्र प्रियो दातो रामो राजीवलोचनः लंकाधिपकुलध्वंसी विभीषण वरप्रदः सीतानंदकरो रामो वीरो वारिधिवन्दनः करदूषण संहारी साकेतपुरवासनः सीतानंदकरो रामो वीरो वारिधिवन्दनः करदूषण संहारी साकेतपुरवासनः चंद्रावलीपतिः कुलः केशी कंसवधूमरः माधवो मधुहा माध्विको माधवो प्रतिकूल केशी कंसवधूमरः माधवो मधुहा माध्विको माधवो मधुः वट्टाटवी गाहमनो धेनुकारिर्धरात्मजः वंशीवट विहारी च गोवर्धनवनाश्रयः मुञ्जाटवी गाहमनो धेनुकारिर्धरात्मजः वंशीवट विहारी च गोवर्धनवनाश्रयः तथा तालवनोत्तेशी भाण्डीरवनशङ्खः तृणावर्त कथाकारी वृषभानुसुतापतिः तथा तालवनोद्देशी भाण्डीरवनशङ्खः तृणावर्त कथाकारी वृषभानुसुतापतिः राधा प्राणसमो राधा वदनाब्ज मधुव्रतः गोपीरञ्जन दैवज्ञो लीला कमल पूजितः राधा प्राण समो राधा वदनाब्ज मधुव्रतः गोपीरञ्जन दैवज्ञो लीला कमल पूजितः क्रीडा कमल संदोहो गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहः क्रीडा कमल संदोहो गोपिका प्रीतिरञ्जनः रञ्जको रञ्जनो रङ्गो रङ्गी रङ्गमहीरुहः कामः कामारि भक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः कामः कामादिभक्तोऽयं पुराणपुरुषः कविः नारदो देवलो भीमो बालो बालमुखाम्बुजः अभयो ब्रह्म साक्षी च योगी रत्नवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवन वल्लभः अम्बुजो ब्रह्म साक्षी च योगी दत्तवरो मुनिः ऋषभः पर्वतो ग्रामो नदी पवन वल्लभः पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां त्राणकर्ता च गणेशो ग्रहिलो ग्रही पद्मनाभः सुरज्येष्ठो ब्रह्मा रुद्रो हि भूषितः गणानां प्राणकर्ता च गणेशो ग्रहिलो ग्रही गणाश्रयो गणाध्यक्षः क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरा वल्लभो धुरी गणाश्रयो गणाध्यक्षः क्रोडीकृतजगत्त्रयः यादवेन्द्रो द्वारकेन्द्रो मथुरा वल्लभो धुरी भ्रमरः कुन्तली कुन्दी सुतरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः भ्रमरः कुन्तली कुन्ती सुतरक्षी महामखी यमुना वरदाता च काश्यपस्य वरप्रदः शङ्खचूडमधोद्दामो गोपीरक्षण तत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः शङ्खचूडमधोद्दामो गोपीरक्षण तत्परः पाञ्चजन्यकरो रामी त्रिरामी वनजो जयः फाल्गुनः फाल्गुनसखो विरागवदकारकः रुक्मणी प्राणनाथश्च सत्यभामा प्रियङ्करः फाल्गुनः फाल्गुनसखो विराधवदकारकः रुक्मिणी प्राणनाथश्च सत्यभामा प्रियङ्करः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसुरो भामो भामको भ्रामको हरिः कल्पवृक्षो महावृक्षो दानवृक्षो महाफलः अंकुशो भूसुरो भामको भ्रामको
सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः सरलः शाश्वतो वीरो यदुवंशी शिवात्मकः प्रद्युम्नो बलकर्ता च प्रहर्ता दैत्यः प्रभुः महाधनो महावीरो वनमाला विभूषणः तुलसीदाम शोभाढ्यो जालंधर विनाशनः महाधनो महावीरो वनमाला विभूषणः तुलसी मला शोभाढ्यो जालंधर विनाशनः शूरः सूर्यो मृकण्डश्च भास्करो विश्वपूजितः रविस्तमोहावन्निश्च वाणवो वनवानरः सूर्य